ନମସ୍କାର, ସୁପ୍ରଭାତ। ଆସନ୍ତୁ, ପ୍ରତିଦିନ ଭଳି ଆଜି ମଧ୍ୟ ଆମର ଏହି ସୁନ୍ଦର ଦିନକୁ ଆରମ୍ଭ କରିବା ଭଗବାନଙ୍କ ନାମ ନେଇ। ପ୍ରଥମେ ସମସ୍ତଙ୍କ ପାଇଁ ମଙ୍ଗଳ କାମନା ପୂର୍ବକ ପ୍ରାର୍ଥନା କରିବା, ତାପରେ ଗାୟତ୍ରୀ ମନ୍ତ୍ର ଉଚ୍ଚାରଣ କରିବା, ଶେଷରେ ସୂର୍ଯ୍ୟ ନମସ୍କାର କରି ବିଦାୟ ନେବା। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। सूर्य नमस्कार। ॐ मित्राय नमः, ॐ रवे नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, भगाय नमः, ॐ कृष्णे नमः, हिरण्यगर्भाय नमः, मारीचे नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, भास्कराय नमः, अमित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, भगाय नमः, कृष्णे नमः, हिरण्यगर्भाय नमः, मारीचे नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, भास्कराय नमः, अमित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, भगाय नमः, कृष्णे नमः, हिरण्यगर्भाय नमः, मारुते नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, भास्कराय नमः, अमित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, भगाय नमः, कृष्णे नमः, हिरण्यगर्भाय नमः, मारुते नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, भास्कराय नमः, अमित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, भगाय नमः, कृष्णे नमः, हिरण्यगर्भाय नमः, मारीचे नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, भास्कराय नमः, अमित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, भगाय नमः, कृष्णे नमः, हिरण्यगर्भाय नमः, मारीचे नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, भास्कराय नमः। शांति पाठ। ओम देव शांति, अंतरिक्ष शांति, पृथ्वी शांति, राप शांति, रोषदेव शांति, वनस्पति शांति, विश्वदेवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिदेव शांति, सामा शांति रेधि। ओम शांति शांति शांति।